संघे शक्ति कलौ युगे संगच्छध्वं संवदध्वं संवो मनांसि जानताम् इति आद्यानां साक्षात्कृत धर्मणां विश्वहिते रतानां विविध विद्या विभूषितानां ऋषीणां तत्वद्रष्टीनां महामहनीयानां महापुरुषाणां वचांसि हृदि निधाय मानवानां राज्यानां राष्ट्राणां च अनेके समूहा एकत्रीभूय मिलित्वा अन्यो अन्यस्य हितं कामयन्तः विविधेषु क्षेत्रेषु विजयं साफल्यं च लभन्ते। कोऽपि एको जनः एकं राज्यं एकं राष्ट्रं वा न तथा विजयी भवितुम् अर्हति यथा परस्परसहयोगेन मिलित्वा संघटितरूपेण पुरुषार्थेन सर्वेषाम् एव कल्याणं भवति। अनया भावनया भाविताः अनेके देशाः वर्तमानसमये अतीव उत्साहेन परस्परप्रीतिभावेन कार्यं कुर्वन्तः सन्ति। एतेषु राष्ट्रस्य समूहस्य नामास्ति G20 अर्थात् 20 राष्ट्राणां समूह। अस्मिन् संघटने प्रायः सर्वाण्येव राष्ट्राणि धनधान्यसम्पन्नानि ज्ञानविज्ञानमण्डितानि वर्तन्ते। अस्य 20 देशात्मकस्य अन्ताराष्ट्रियसमूहस्य निर्माणं प्रथमं सम्मेलनं च 99-19 तमे वर्षे अभवत्। विभिन्नविषयेषु परस्परं मिलित्वा विचारविमर्शकरणम् अस्य समूहस्य उद्देश्यम् आसीत्। आदौ प्रामुख्येन वैश्विक अर्थव्यवस्था, वित्तीय स्थिरता, तरलता, वैश्विक व्यापारः, निवेशः, बैंकिंग, आर्थिक विकासादि विषयान् अवलम्ब्य अस्मिन् संघटने विमर्शः क्रियते स्म। ऑस्ट्रेलिया, अर्जेंटीना, ब्राजील, कनाडा, चीन, फ्रांस, जर्मनी, भारत, इंडोनेशिया, इटली, जापान, मेक्सिको, रूस, सऊदी अरब, दक्षिण अफ्रीका, दक्षिण कोरिया, तुर्की, यूके, यूएसए, यूरोपियन काउंसिल इत्येते अस्य विश्वव्यापक संघस्य सदस्यदेशाः सन्ति। अस्य समूहस्य वार्षिक सम्मेलनानि विविधेषु देशेषु समायोज्यन्ते। तत्र च वैश्विक विषयेषु चर्चा प्रवर्तते। तत्र प्रामुख्येन अंतर्राष्ट्रीय व्यापार, अर्थव्यवस्था, जलवायु परिवर्तनं, क्रमिक विकासादि विषयेषु चिन्तनं विधीयते। एतान् अतिरिच्य अन्यान् प्रासंगिकान् महत्वपूर्ण विषयान् आश्रित्यापि विमर्शः क्रियते। मान्यः, अस्माकं भारतीयानां कृते गौरवास्पदम् इदं यद् अस्मिन् ऐतिहासिके वर्षे भारतदेशः अस्य देशस्य च महामहिमाशाली विश्वनायकरूपेण जगति देदीप्यमानः प्रधानपतिपदम् अलङ्कुर्वाणः माननीयः श्री नरेन्द्र मोदी महोदयः समूहस्य अस्य सभापतिपदं विभूषयति। गतवर्षे दिसम्बर मासस्य प्रथमे दिने भारतदेशेन इयम् अध्यक्षता सम्प्राप्ता। अस्य वर्षस्य नवम्बर मासस्य 30 तारिकापर्यन्तं वयम् अध्यक्षपदभारं वक्ष्यामः। अस्मिन् संवत्सरे अस्माभिः अनेकानि कार्याणि करणीयानि सन्ति। षण्मासात्मके काले भारतस्य विविधेषु महानगरेषु शिक्षा, स्वास्थ्य, पर्यावरण, विश्वशान्ति, नारीविमर्श, साहित्य, संगीतादि अनेकान् विषयान् आश्रित्य बहूनि सम्मेलनानि आयोजितानि विविधक्षेत्राणाम् अग्रणी महानुभावैः। अस्माकं भारतीयानां कृते सुमहान् अयम् अवसरः। पुराकाले अस्माकं देशोऽयं विश्वगुरुपदे प्रतिष्ठितो बभूव। अत्रत्यः महापुरुषाः, आचार्याः, गुरवः, राजानः, कृषकाः, वैज्ञानिकाः स्वस्वविषये परं पारङ्गताः आसन्। नालन्दा, तक्षशिलादि विश्वविख्यातेषु विश्वविद्यालयेषु उच्चशिक्षां प्राप्तुं वैदेशिकाः अत्र समायान्ति स्म। वयं ज्ञानमण्डिताः, संस्कृतिरक्षकाः, विश्वशान्ति उपासकाः अभूम। अत्र सत्य, अहिंसा, करुणा, प्रेम, समर्पणादि श्रेष्ठ गुणानां प्राचुर्यम् आसीत्।
परस्परं प्रीतिभावापन्नः मैत्रीसूत्रबद्धः सर्वे जनाः अन्यो अन्यस्य कल्याणं कामयन्ते स्म। इदानीं 20 देशानां समूहस्य वरिष्ठाः मान्याः सदस्याः भारतं द्रष्टुम् अत्रत्याम् अर्थव्यवस्थां, शिक्षा, स्वास्थ्यविषयकं च स्वरूपम् अवलोकयितुम् आगमिष्यन्ति। अस्माकं केन्द्रीयसर्वकारः तथा च राज्यानां प्रमुखाः नेतारः अवसरे अस्मिन् भारतस्य उत्तमं स्वरूपं प्रदर्शयितुं कृतसङ्कल्पाः वर्तन्ते। सौभाग्यात् भारते आयोज्यमानानां G20 कार्यक्रमाणां ध्येयवाक्यमस्ति वसुधैव कुटुम्बकम्। अस्माकं तु सहस्रवर्षेभ्यः उद्घोषो अस्ति अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। वयं तु निखिलं विश्वं परिवारमेव मन्यामहे। अस्माकं कृते न कोऽपि परकीयः। वेदेषु एवं विधाः प्रत्युत्पादकाः अनेके मन्त्रा वर्तन्ते। अथर्ववेदस्य भूमिसूक्ते 63 मन्त्रेषु पृथिव्याः वन्दनां कुर्वाणाः ऋषयः गायन्ति माता भूमि पुत्रो अहं पृथिव्याः। इयं निखिलापि भूमि मम मातृरूपा। अहं च अस्याः पृथिव्याः पुत्रो अस्मि। अत्राहं भारतदेशस्य कस्यापि राज्यस्य वा पुत्रो अस्मि इति नोदीर्यते। एकस्मिन् मन्त्रे उपदिश्यते सौहृदयं सामनस्यम् अविद्वेषं कृणोमि वः अन्यो अन्यम् अभिहर्यत वत्सं जातमिवाग्न्या। यथा अग्न्या हन्तुम् अयोग्या गौ सद्यो जातं स्वं वत्सनं स्निह्यति तथैव वयमपि सर्वे विश्वस्थाः जनाः परस्परं स्नेहेन आत्मीयभावेन च व्यवहरेम। अद्य विश्वगगने अशान्तेः, युद्धस्य, आतङ्कवादस्य, भ्रष्टाचारस्य च कृष्णमेघाः भयम् उत्पादयन्ति। एकवर्षादपि अधिककालात् रूस यूक्रेन देशयोः भीषणं युद्धं प्रचलति। अस्मिन् युद्धे सहस्रशः लक्षशः सैनिकाः जनाश्च कालकवलिताः सञ्जाताः। अन्येषु अनेकेषु देशेषु युद्धविभीषिकां दृष्ट्वा कम्पन्ते अस्माकं हृदयानि। न जाने कदा अशान्तिवह्नौ निखिलम् अपि विश्वं दग्धं भवेत्। वेदेषु, उपनिषत्सु, श्रीमद्भगवद्गीतायां च विश्वशान्तिस्थापकाः सहस्रशः सन्देशाः प्राप्यन्ते। भारतीया संस्कृति कदापि दरिद्रतां न प्रशंसति। तत्र तु भूयो भूयः परमेश्वरः प्रार्थ्यते वयं स्याम पतयो रयिणाम् अग्ने नय सुपथाराय। रयि शब्दः धन शब्दस्य पर्यायो वर्तते। परं राधाने धातोः निष्पन्नः रयि शब्दः तद्धनं संकेतयति यद्धनम् अन्येषां मानवानां हिताय दीयते। स्वस्य कृते व्ययीकृतं धनं न अभिनन्द्यते। आसीत् कोऽपि स्वर्णिमः कालः यदा भारतदेशोऽयं स्वर्णचट्का नाम्ना प्रसिद्धो बभूव। मैत्रीभावं पुष्णातुम् अस्माकं प्राचीनसाहित्ये अनेकैः प्रकारैः जनाः प्रेरिताः। यथा मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे। पुमान् पुमांसं परिपातु विश्वतः। पर्यावरण संरक्षणार्थमपि अस्माकं पूर्वजाः सततं जागरूकाः अभवन्। वर्तमानसमये नानाविधवाहनैः, वातानुकूलितसंयन्त्रैः, विलासितापूर्णजीवनाय निर्मितैः भौतिकसाधनैः पर्यावरणं दूषितं जायते। तस्य रक्षणार्थं वृक्षारोपणं, गृहे गृहे अग्निहोत्र अनुष्ठानं, प्राकृतिकं जीवनं, कूप नदी नदानां रक्षणम् इत्यादि अनेकैः उपायैः पर्यावरण संरक्षणं करणीयम्। एषः 20 देशानां समूहो यदि एतान् सर्वान् विश्वकल्याणकरान् भारतीयमनीषिभिः प्रतिपादितान् उपायान् अङ्गीकरोति चेत् समग्रस्यापि विश्वस्य कल्याणम् एव भविष्यति, नात्र संशयावसरः। अस्माकं भारतीयानां कृते
स्वर्णिमो अयं कालः यदा समूह विंशति माध्यमेन सर्वत्र शान्तिं मैत्रीभावं भ्रातृभावं च स्थापयितुं वयं जागरूकाः भूत्वा अन्यान् मोहग्रस्तान् जनान् देशान् वा सुखशान्तिमार्गं दर्शयेम। वयं तु सर्वदा सर्वेषु कार्यक्रमेषु यज्ञादि कर्मसु द्यौ शान्तिः, अन्तरिक्षं शान्तिः, पृथिवी शान्तिः, आपः शान्तिः, औषधयः शान्तिः, वनस्पतयः शान्तिः, विश्वे देवाः शान्तिः, ब्रह्म शान्तिः, सर्वं शान्तिः, शान्तिरेव शान्तिः, सामा शान्तिरेधि इति उच्चारयन्तः प्रतिदिनं प्रातः सायं विश्वशान्तिरेव कामयामहे। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इत्यस्ति अस्माकं हार्दिकी प्रार्थना। अस्माकं देशस्य प्रातः स्मरणीयः स्वामी विवेकानन्द सदृशाः महापुरुषाः यत्र कुत्रापि विदेशेषु गता ते प्रेम्णः अहिंसायाः विश्वबन्धुत्वस्य च सांस्कृतिकदूतरूपेण उद्घोषका एव बभूव। वर्तमानकालेऽपि गौतम बुद्ध, जगद्गुरु शंकराचार्य, महर्षि दयानंद, गुरुनानक, महात्मा कबीर, गोस्वामी तुलसीदास प्रभृतीनां प्रातः स्मरणीयानां महामानवानां पावनाः विचाराः सन्देशाश्च संसारे शान्ति संस्थापकाः भविष्यन्ति नात्र सन्देहः। अस्माकं महनीयं कर्तव्यमस्ति वसुधैव कुटुम्बकं माता भूमि पुत्रोऽहं पृथिव्याः कृण्वन्तो विश्वमार्यं वन्दे मातरम् इत्यादि उद्घोषै निखिलाम् एव धरणीं गुञ्जायमानं कुर्याम। जयतु भारतं, जयतु विश्वं, जयतु भारतीया संस्कृति, जयतु 20 देशानां समूह।